मृत्युम्ना पाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम। मृत्युम्ना पाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम। मृत्युम्ना पाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम। मृत्युम्ना पाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम। मृत्युम्ना पाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम। मृत्युम्ना पाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम। मृत्युम्ना पाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम। मृत्युम्ना पाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम। मृत्युम्ना पाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम। मृत्युम्ना पाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम। मृत्युम्ना पाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम। मृत्युम्ना पाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम। मृत्युम्ना पाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम।
मृत्युम्नापाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम। मृत्युम्नापाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम। मृत्युम्नापाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम। मृत्युम्नापाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम। मृत्युम्नापाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम। मृत्युम्नापाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम। मृत्युम्नापाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम। मृत्युम्नापाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम। मृत्युम्नापाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम। मृत्युम्नापाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम। मृत्युम्नापाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम। मृत्युम्नापाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम। मृत्युम्नापाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम।
मृत्युम्ना पाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम। मृत्युम्ना पाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम। मृत्युम्ना पाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम। मृत्युम्ना पाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम। मृत्युम्ना पाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम। मृत्युम्ना पाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम। मृत्युम्ना पाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम। मृत्युम्ना पाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम। मृत्युम्ना पाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम। मृत्युम्ना पाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम। मृत्युम्ना पाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम। मृत्युम्ना पाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम। मृत्युम्ना पाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम।
मृत्युम्नापाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम। मृत्युम्नापाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम। मृत्युम्नापाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम। मृत्युम्नापाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम। मृत्युम्नापाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम। मृत्युम्नापाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम। मृत्युम्नापाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम। मृत्युम्नापाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम। मृत्युम्नापाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम। मृत्युम्नापाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम। मृत्युम्नापाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम। मृत्युम्नापाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम। मृत्युम्नापाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम।
मृत्युम्ना पाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम। मृत्युम्ना पाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम। मृत्युम्ना पाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम। मृत्युम्ना पाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम। मृत्युम्ना पाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम। मृत्युम्ना पाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम। मृत्युम्ना पाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम। मृत्युम्ना पाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम। मृत्युम्ना पाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम। मृत्युम्ना पाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम। मृत्युम्ना पाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम। मृत्युम्ना पाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम। मृत्युम्ना पाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम।
मृत्युम्नापाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम। मृत्युम्नापाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम। मृत्युम्नापाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम। मृत्युम्नापाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम। मृत्युम्नापाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम। मृत्युम्नापाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम। मृत्युम्नापाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम। मृत्युम्नापाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम। मृत्युम्नापाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम। मृत्युम्नापाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम। मृत्युम्नापाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम। मृत्युम्नापाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम। मृत्युम्नापाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम।
मृत्युम्नापाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम। मृत्युम्नापाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम। मृत्युम्नापाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम। मृत्युम्नापाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम। मृत्युम्नापाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम। मृत्युम्नापाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम। मृत्युम्नापाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम। मृत्युम्नापाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम। मृत्युम्नापाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम। मृत्युम्नापाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम। मृत्युम्नापाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम। मृत्युम्नापाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम। मृत्युम्नापाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम।
मृत्युम्नापाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम। मृत्युम्नापाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम। मृत्युम्नापाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम। मृत्युम्नापाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम। मृत्युम्नापाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम। मृत्युम्नापाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम। मृत्युम्नापाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम। मृत्युम्नापाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम। मृत्युम्नापाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम। मृत्युम्नापाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम। मृत्युम्नापाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम। मृत्युम्नापाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम। मृत्युम्नापाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम।
मृत्युम्ना पाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम। मृत्युम्ना पाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम। मृत्युम्ना पाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम। मृत्युम्ना पाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम। मृत्युम्ना पाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम। मृत्युम्ना पाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम। मृत्युम्ना पाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम। मृत्युम्ना पाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम। मृत्युम्ना पाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम। मृत्युम्ना पाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम। मृत्युम्ना पाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम। मृत्युम्ना पाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम। मृत्युम्ना पाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम।
मृत्युम्नापाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम। मृत्युम्नापाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम। मृत्युम्नापाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम। मृत्युम्नापाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम। मृत्युम्नापाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम। मृत्युम्नापाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम। मृत्युम्नापाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम। मृत्युम्नापाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम। मृत्युम्नापाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम। मृत्युम्नापाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम। मृत्युम्नापाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम। मृत्युम्नापाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम। मृत्युम्नापाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम।
मृत्युम्ना पाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम। मृत्युम्ना पाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम। मृत्युम्ना पाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम। मृत्युम्ना पाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम। मृत्युम्ना पाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम। मृत्युम्ना पाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम। मृत्युम्ना पाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम। मृत्युम्ना पाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम। मृत्युम्ना पाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम। मृत्युम्ना पाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम। मृत्युम्ना पाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम। मृत्युम्ना पाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम। मृत्युम्ना पाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम।
मृत्युम्ना पाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम। मृत्युम्ना पाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम। मृत्युम्ना पाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम। मृत्युम्ना पाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम। मृत्युम्ना पाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम। मृत्युम्ना पाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम। मृत्युम्ना पाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम। मृत्युम्ना पाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम। मृत्युम्ना पाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम। मृत्युम्ना पाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम। मृत्युम्ना पाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम। मृत्युम्ना पाशदण्डाभ्यां कालेन शामया सह त्रयोदशां दीपदानात् सूर्यजः प्रियतां मम।